ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यौणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र दिवादिप्रकरणं पठन्तः स्मः। तिङन्तभागे दिवादिप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र आदौ तावत् दिवुक्रीडा विजिगीषा व्यवहारद्युतिस्तुतिमोदमादस्वप्नकान्तिगतिषु इति एषु अर्थेषु तत्र अयं धातुः पठितुम् आरब्धः। तत्र आरम्भे ग्रन्थकारेण उक्तं धृषन्ताः परस्मैपदिनः भवन्ति इति। इतः आरभ्य ततः दिवादिगणे विकरणव्यवस्था ज्ञाता दिवादिभ्यः शन् इत्यनेन सूत्रेण। तत्र शपः अपवादः एषः भवति। शप् च सार्वधातुके परतः भवति। अतः सार्वधातुकलकारविषयः अयं श्यन्, नाम यत्र यत्र शप् आगच्छति तत्र तत्र शपं प्रबाध्य एव प्रवर्तते अयं श्यन् इति अस्माभिः तत्र पठितम्। ततः शिवुतन्तुसन्ताने स्रिवुगतिशोषणयोः ष्ठिवुनिरसने श्णुसु अदने षणसु निरसने क्नसु हवर्णदीप्त्योः व्युषदाहे प्लुष इत्यपि दाहे नृतिगात्रविक्षेपे इति एतावन्तः धातवः पठिताः। नृतिगात्रविक्षेपे इत्यत्र सेसिचि कृतच्रितच्छ्रिदत्तृनृतः इति कश्चन विशेषः पठितः। एतेन सूत्रेण उक्तम् एभ्यः परस्य सिज्भिन्नस्य सादेः आर्धधातुकस्य इड्वा स्यात् विकल्पेन इडागमः स्यात् इत्युक्तम्। ततः त्रसि उद्वेगे कुथ पूतीभावे पुथ हिंसायां गुधपरिवेष्टने क्षिपप्रेरणे पुष्पविकसने तिमष्टिमष्टीम आर्द्रीभावे इति एते अन्ये च धातवः अस्माभिः पठिताः। तत्र गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः अस्माभिः पठिताः। आम्, त्रसि उद्वेगे वाजृभ्रमुत्रसाम् इत्येवात्वाभ्यासविकल्पौ मत्वा आहा त्रेसतुः तत्र सतुरिति कूथपूतिभाव इति। ततः पवित्रीभवने इत्यर्थः दुर्गन्धकरणे इति वा। ततः पूतिगन्धस्तु दुर्गन्धः इत्यमरः इत्युक्तम्। ततः तिमष्टिमष्टीमेति द्वितीयतृतीयौ शोपदेशौ द्वितीय इदुपदः तृतीयस्तु ईदुपदः इति तत्र उक्तम्। एतावत्पर्यन्तः च व्याख्यागतः भागः पठितः। एतावान् विशेषश्च अस्मिन् पाठे अस्माभिः पठितः। अयं तत्र प्रथमः पाठः दिवादिप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे दिवादिप्रकरणस्यास्य द्वितीयः पाठः आरब्धः भवति। व्याख्यात्रा तु यद्यपि अग्रिमः धातुः आरभ्यमाणः वर्तते, नाम अग्रे कश्चन धातुः उच्यमानः वर्तते शः इति, परन्तु ततः पूर्वं मूले सन्ति अन्येपि केचन धातवः। तेषां धातूनां रूपाणि वयं वदामः। सः धातुः भवति व्रीड चोदने लज्जायाञ्च इति। चोदनं नाम प्रेरणं, लज्जा
तत्तु अस्माभिः ज्ञायते एव। इति अर्थद्वये अयं धातुः भवति। तत्र कथं रूपाणि इति चेत् रूपाणि वदामः। लटि व्रीड्यति, व्रीड्यतः, व्रीड्यन्ति, व्रीड्यसि, व्रीड्यथः, व्रीड्यथ, व्रीड्यामि, व्रीड्यावः, व्रीड्यामः। लिटि विव्रीडा, विव्रीडतुः, विव्रीडुः, विव्रीडिथ, विव्रीडथुः, विव्रीडा, विव्रीडा, विव्रीडिव, विव्रीडिम। लुटि व्रीडिता, व्रीडितारौ, व्रीडितारः, व्रीडितासि, व्रीडितास्थः, व्रीडितास्था, व्रीडितास्मि, व्रीडितास्वः, व्रीडितास्मः। लृटि व्रीडिष्यति, व्रीडिष्यतः, व्रीडिष्यन्ति, व्रीडिष्यसि, व्रीडिष्यथः, व्रीडिष्यथा, व्रीडिष्यामि, व्रीडिष्यावः, व्रीडिष्यामः। लोटि व्रीड्यतु, व्रीड्यतात्, व्रीड्यतां, व्रीड्यन्तु, व्रीड्य, व्रीड्यतात्, व्रीड्यतं, व्रीड्यत, व्रीड्यानि, व्रीड्याव, व्रीड्याम। लङि अव्रीड्यत्, अव्रीड्यताम्, अव्रीड्यन्, अव्रीड्यः, अव्रीड्यतम्, अव्रीड्यत, अव्रीड्यम्, अव्रीड्याव, अव्रीड्याम। विधिलिङि व्रीड्येत्, व्रीड्येतां, व्रीड्येयुः, व्रीड्येः, व्रीड्येतं, व्रीड्येत, व्रीड्येयं, व्रीड्येव, व्रीड्येम। आशीर्लिङि व्रीड्यात्, व्रीड्यास्तां, व्रीड्यासुः, व्रीड्याः, व्रीड्यास्तं, व्रीड्यास्ता, व्रीड्यासं, व्रीड्यास्व, व्रीड्यास्म। लुङि अव्रीडीत्, अव्रीडिष्टाम्, अव्रीडिषुः, अव्रीडीः, अव्रीडिष्टम्, अव्रीडिष्ट, अव्रीडिषम्, अव्रीडिष्व, अव्रीडिष्म। इति लुङि रूपाणि भवन्ति। लृङि अव्रीडिष्यत्, अव्रीडिष्यताम्, अव्रीडिष्यन्, अव्रीडिष्यः, अव्रीडिष्यतम्, अव्रीडिष्यत, अव्रीडिष्यन्, अव्रीडिष्याव, अव्रीडिष्याम। इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः अस्ति इष गतौ, गत्यर्थकः अयं धातुः भवति। सम्यक् तस्यापि एकं रूपं दत्तं इष्यति इति। सम्यक् इष्यति, इष्यतः, इष्यन्ति, इष्यसि, इष्यथः, इष्यथ, इष्यामि, इष्यावः, इष्यामः। लिटि तु अत्र येष अभ्यासस्यासवर्णे इत्यादीनि सूत्राणि अत्र स्मर्तव्यानि। सम्यक् येष, ईषतुः, ईषुः, येषिथ, ईषथुः, ईषा, येष, ईशिव, ईशिम। तत्र लुटि एषिता, एषितारौ, एषितारः, एषितासि, एषितास्थः, एषितास्था, एषितास्मि, एषितास्वः, एषितास्मः। लृटि एषिष्यति, एषिष्यतः, एषिष्यन्ति, एषिष्यसि, एषिष्यथः, एषिष्यथा, एषिष्यामि, एषिष्यावः, एषिष्यामः। लोटि इष्यतु, इष्यतात्, इष्यताम्, इष्यन्तु, इष्य, इष्यतात्, इष्यतम्, इष्यत, इष्याणि, इष्याव, इष्याम। लोटि एकवचने णत्वं समर्थव्यम्। ततः लङि ऐष्यत् आडागमः भविष्यति। ऐष्यत्, ऐष्यताम्, ऐष्यन्, ऐष्यः, ऐष्यतम्, ऐष्यत, ऐष्यम्, ऐष्याव, ऐष्याम। विधिलिङ्लकारे इष्येत्, इष्येताम्, इष्येयुः, इष्येः, इष्येतम्, इष्येत, इष्येयम्, इष्येव, इष्येम। सम्यक् ततः आशीर्लिङ्लकारे ईष्यात्, ईष्यास्ताम्, ईष्यासुः, ईष्याः, इष्याः, इष्यास्तम्, इष्यास्त, इष्यासम्, इष्यास्व, इष्यास्म। लुङ्लकारे तदेव आड्जादिनाम् आटश्च इति स्मर्तव्यं। यतोहि अजादिः धातुः लङ्लकारवत्, नाम लङ्लकारवत् आडजादिनाम् इत्यादि व्यवस्था स्मर्तव्या। ऐषीत्, ऐशिष्टाम्, ऐशिषुः, ऐषीः, ऐशिष्टम्, ऐशिष्टा, ऐशिषम्, ऐशिष्व, ऐशिष्म। ततः लृङ्लकारे ऐशिष्यत्, ऐशिष्यताम्, ऐशिष्यन्, ऐशिष्यः, ऐशिष्यतम्, ऐशिष्यत, ऐशिष्यम्, ऐशिष्याव, ऐशिष्याम। इति इमानि क्रियापदानि अस्य धातोः सर्वस्मिन् लकारे भवन्ति। ततः अग्रे धातुः पठ्यते
शः शुः चक्यर्थे इति व्याख्याता अत्र कथयन्नस्ति। किं कथयति इति चेत् शोपदेशौ नाम एतौ शोपदेशौ स्तः इति। तत्र चक्यर्थः नाम तृप्त्यर्थः। किं कथयन्नस्ति व्याख्याता पश्यामः। कथयति चक्यर्थस्तृप्तिरिति यद्यपि चकतृप्तौ प्रतिघाते च इत्युक्तम् एवं खलु पूर्वं, तथापि तृप्तिरेव इह विवक्षिता। कुतः? कथयति व्याख्यानात्। शुहेः नपुंसके भावे क्तः इति क्तप्रत्यये अस्तु। एषः शुः धातुविषये अग्रे विशेषं वक्तुम् आरब्धवान्। अस्तु, आदौ वयं शः धातोः रूपाणि वदामः, अथवा अस्तु विशेषमेव पश्यामः आदौ। कथयति शुहेः नपुंसके भावे क्तः इति क्तप्रत्यये सुहितशब्दः सिद्धः भवति। कथयति सुहितस्तृप्तिरिति पूर्णगुण इति सूत्रे कैयटः। तदस्माभिः पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इत्यत्र पठितमपि आसीत्, भवन्तः स्मरेयुः। पूर्णगुणसुहितार्थ, तत्र सुहित इति शब्दः अपि पठितः अस्ति। समीचीनम्। अस्तु, तर्हि इदम् अनुसन्धानं कृत्वा व्याख्यात्रा अस्माकं कृते उक्तम्। उद्ग्रन्थे अपि कदाचित् अयं विषयः स्यात्, द्रष्टव्यं। सम्यक्। अस्तु, अधुना रूपाणि वदामः। शः धातोः एकं रूपं मूले दत्तमस्ति, सह्यति इति। कोऽर्थः? तृप्तः भवति, अकर्मकः अयं धातुः। सह्यति सह्यतः सह्यन्ति, सह्यसि सह्यथः सह्यथ, सह्यामि सह्याव सह्याम। लिटि एत्वाभ्यासलोपौ स्मर्तव्यौ। ससाह सेहतुः सेहुः, सेहितः सेहथुः सेह, ससह ससाह नैव ससा एवम् अणुत्तमो वा। ससाह ससह सेहिव सेहिम। ततः लोटि सहिता सहितारौ सहितारः, सहितासि सहितास्थः सहितास्थ, सहितास्मि सहितास्वः सहितास्मः। लृटि सहिष्यति सहिष्यताः सहिष्यन्ति, सहिष्यसि सहिष्यथः सहिष्यथ, सहिष्यामि सहिष्यावः सहिष्यामः। लोटि सह्यतु सह्यतात् सह्यतां सह्यन्तु, सह्य सह्यतात् सह्यतं सह्यत, सह्यानि सह्याव सह्याम। लङि असह्यत असह्यताम् असह्यन्, असह्यः असह्यतम् असह्यत, असह्यम् असह्याव असह्याम। विधिलिङि सह्येत् सह्येतां सह्येयुः, सह्येः सह्येतं सह्येत, सह्येयं सह्येव सह्येम। आशीर्लिङि सह्यात् सह्यास्तां सह्यासुः, सह्याः सह्यास्तं सह्यास्त, सह्यासं सह्यास्व सह्यास्म। ततः लुङ्लकारे असहीत असहिष्टाम् असहिषुः खलु ण्यन्तक्षणश्वजागरणिष्वेदिताम् इत्यनेन वृद्धिनिषेधः अत्र द्रष्टव्यः। असहीत असहिष्टाम् असहिषुः, असहीः असहिष्टम् असहिष्टा, असहिषम् असहिष्व असहिष्म। ततः लृङ्लकारे असहिष्यत् असहिष्यताम् असहिष्यन्, असहिष्यः असहिष्यतम् असहिष्यत, असहिष्यम् असहिष्याव असहिष्याम इति इमानि रूपाणि तत्र भवन्ति। अग्रे सुः धातुः वर्तते, अर्थात् शुः वर्तते, धात्वादेशः स इति कृत्वा सुः इति भवति। अस्य रूपाणि वदामः। सुह्यति सुह्यतः सुह्यन्ति, सुह्यसि सुह्यथः सुह्यथ, सुह्यामि सुह्यावः सुह्यामः। लिटि सुषोः सुषुहतुः सुषुहुः, सुषोहिथ सुषुहथुः सुषुह, सुषोः सुषुहिव सुषुहिम। लुटि सोहिता सोहितारौ सोहितारः, सोहितासि सोहितास्थः सोहितास्थ, सोहितास्मि सोहितास्वः सोहितास्मः। लृटि सोहिष्यति सोहिष्यतः सोहिष्यन्ति, सोहिष्यसि सोहिष्यथः सोहिष्यथ, सोहिष्यामि सोहिष्यावः सोहिष्यामः। लोटि सुह्यतु सुह्यतात् सुह्यतां सुह्यन्तु, सुह्य सुह्यतात् सुह्यतं सुह्यत, सुह्यानि सुह्याव सुह्याम। लङि
असुह्यत् असुह्यताम् असुह्यन् असुह्यः असुह्यतम् असुह्यत असुह्यम् असुह्याव असुह्याम। ततः विधिलिङ्गि सुह्येत् सुह्येतां सुह्युः सुह्येः सुह्येतं सुह्येत सुह्येयं सुह्येव सुह्येम। आशीर्लिङ्गि सुह्यात् सुह्यास्तां सुह्यासुः सुह्याः सुह्यास्तं सुह्यास्त सुह्यासं सुह्यास्व सुह्यास्म। ततः लुङि असोहीत असोहिष्टाम् असोहिषुः असोहीः असोहिष्टम् असोहिष्ट असोहिषम् असोहिष्व असोहिष्म। तृङि असोहिष्यत् असोहिष्यताम् असोहिष्यन् असोहिष्यः असोहिष्यतम् असोहिष्यत असोहिष्यम् असोहिष्याव असोहिष्याम इति एतद् धातुगतः विशेषः भवति। अग्रे जृषध्रुषवयोहानौ सेट्कौ जीर्यति इति लट्लकारस्य प्रथमपुरुषस्य एकवचनस्य रूपं कथयति। जृष इति धातोः तत्र एवं कथयति। जीर्यति इति रूपं साधितवान् खलु। जृष इति धातोः स्यात् कथयति, प्रक्रियां कथयति। ऋत इद्धातोः इति इत्वे हलिच इति दीर्घः इति भावः। आमां, परन्तु एकः विषयः अत्र स्पष्टः कर्तव्यः। किम् एतौ द्वौ अपि धातुः शितौ स्तः वा न वा? एवं खलु। षकारस्य इति संज्ञा अत्र स्यात्, अतः एव जीर्यति इति स्यात्, अन्यथा षकारस्य श्रवणं न स्यात्। षिदबिदहादिभ्योम् इति च प्रयोजनं तत्र षित्करणे स्यात्, अथवा एतादृशानि अन्यानि अपि प्रयोजनानि शक्यन्ते, इदमपि स्यात् वा न वा? अतः षित् अस्ति इदं धातुद्वयम् इति अत्र अस्माभिः अवधानं कर्तव्यम्। तेन भ्रमः न भविष्यति। सम्यक्, अस्तु। तर्हि अधुना तर्हि जृ इति अस्ति धातुः इति मत्वा पश्यन्तु। ऋत् धातुः इति इत्वे सम्यक् किं जातं? जिर् ति शन् जिर् यति हलिच इति दीर्घः इकारस्य ईकारः जीर् यति जीर्यति इति भावः। अग्रे कथयति अतुसादौ ऋच्छत्रुताम् इति गुणे रपरत्वे वाजृभ्रमतृसाम् इति एत्वाभ्यासलोपविकल्पः इति भावः। सम्यक्। अतः तत्र अतुसादौ इदं खलु उच्यमानं वर्तते। आम्, अतुस् क्व आगच्छति? अतुस्तु विषयः लिटः वर्तते। तर्हि आदौ लटः रूपाणि वदामः। अस्तु। जीर्यति जीर्यतः जीर्यन्ति जीर्यसि जीर्यथः जीर्यथ जीर्यामि जीर्यावः जीर्यामः। सम्यक्। लिटि जजार जजरतुः जजरुः जजरिथ जजरथुः जजर जजार जजर जजरिव जजरिम। एवं खलु। वाजृभ्रमुत्रसाम् इति एत्वाभ्यासलोपौ एषः कथयन्नस्ति। कः? व्याख्याता। तथा चेत् अन्यविधानि रूपाणि कथं? नाम अतुसादौ जेरतुः जेरुः जेरिथ जेरथुः जेर जेरिव जेरिम इति तत्र विकल्पः अपि द्रष्टव्यः। विकल्पसहितानि रूपाणि वदामि चेत् जजार जजरतुः जेरतुः जजरुः जेरुः इति प्रथमपुरुषः, जजरिथ जेरिथ जजरथुः जेरथुः जजरजेर इति मध्यमपुरुषः, जजार जजर जजरिव जेरिव जजरिम जेरिम इति उत्तमपुरुषः च भवति। उत्तमपुरुषस्य च इमानि रूपाणि भवन्ति। समीचीनम्। अग्रे कथयति वृतो वा इति मत्वा आहा। विकल्पेन इड् भवति खलु वृतो वा इत्यनेन। तत् पुरस्कृत्य कथयति जरिता जरीता इति।
विकल्पेन एवम् इडागमः। जरिता जरीता, तर्हि तत्र जरिता जरितारौ जरितारः जरितासि जरितास्थः जरितास्थ जरितास्मि जरितास्व जरितास्मः पक्षे जरीता जरीतारौ जरीतारः जरीतासि जरीतास्थः जरीतास्थ जरितास्मि जरितास्वः जरितास्मः। वृतो वा इत्यनेन विकल्पेन इटः दीर्घः भवति इति स्मर्तव्यम्। विकल्पेन इट् न विकल्पेन इटः दीर्घः भवति। सूत्रं चेदं पूर्वम् अस्माभिः पठितम् अस्त्येव। सम्यक्। इति लुटिरूपाणि। लृटि अत्र विवृतो वा इत्यस्य प्रवृत्तिः। अतः जरिष्यति जरिष्यतः जरिष्यन्ति जरिष्यसि जरिष्यथः जरिष्यथ जरिष्यामि जरिष्यावः जरिष्यामः इति इटः पक्षे। अधुना इटः दीर्घपक्षे जरीष्यति जरीष्यतः जरीष्यन्ति जरीष्यसि जरीष्यथः जरीष्यथ जरीष्यामि जरीष्यावः जरीष्यामः। समीचीनं। ततः अग्रे लोट् लकारः भवति। जीर्यतु जीर्यतात् जीर्यतां जीर्यन्तु जीर्य जीर्यतात् जीर्यतं जीर्यत जीर्याणि र्याणि अत्र णत्वं कर्तव्यं। जीर्याणि जीर्याव जीर्याम लङि। अजीर्यत् अजीर्यताम् अजीर्यन् अजीर्यः अजीर्यतम् अजीर्यत अजीर्यम् अजीर्याव अजीर्याम। विधिलिङि मूले एकं रूपं दत्तमस्ति जीर्येत् इति। व्याख्यातः काचित् चर्चा क्रियमाणा अस्ति, अग्रे पश्यामः। न सः तु अन्यं धातुमादाय आरब्धवान्। जीर्येत् जीर्येतां जीर्येयुः जीर्येः जीर्येतं जीर्येत जीर्येयं जीर्येव जीर्येम। समीचीनम्। इति इमानि रूपाणि विधिलिङ्गकारे भवति। आशीलिङ्गः अपि रूपं मूले एकं दत्तमस्ति। जीर्यात् जीर्यात् जीर्यास्तां जीर्यासुः जीर्याः जीर्यास्तं जीर्यास्त जीर्यासं जीर्यास्व जीर्यास्म। लुङि कश्चन विशेषः व्याख्यात्रा मूले एव उच्यमानः अस्ति। जृस्तम्भु एवं खलु। जृस्तम्भुं मृचुं मृचु गृचु गृचु गृञ्जुष्विभ्यश्च इति सूत्रं पूर्वं पठितमस्ति। कथयति इति अङ् वा विकल्पेन अङ् भवति इति। रुदृशोङि गुणः अजरत् अजारीत् अजारिष्टां। तर्हि द्विविधानि रूपाणि अत्र भविष्यन्ति। अजरत् अजरत् अजरताम् अजरन् अजरः अजरतम् अजरत अजरम् अजराव अजराम इति अङः पक्षे। अङभावपक्षे तु अजारीत् अजारिष्टाम् अजारिषुः अजारीः अजारिष्टम् अजारिष्टा अजारिषम् अजारिष्व अजारिष्मा। वृतो वा लृङ्लकारेऽपि स्मर्तव्यम्। अतः अजरिष्यत् अजरिष्यताम् अजरिष्यन् अजरिष्यः अजरिष्यतम् अजरिष्यत अजरिष्यम् अजरिष्याव अजरिष्याम। ततः इटः दीर्घपक्षे अजरीष्यत् अजरीष्यताम् अजरीष्यन् अजरीष्यः अजरीष्यतम् अजरीष्यत अजरीष्यम् अजरीष्याव अजरीष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। इति जृष् इति धातोः विशेषः। इदानीं तत्रैव अन्योपि धातुः पठितः खलु अस्माभिः। कः? झृष इति। सोऽपि अस्मिन्नेव अर्थे भवति। षित् च वर्तते, तस्यापि एवमेव रूपाणि भविष्यन्ति। मूले तत्र झीर्यति जझरतुः अझारीति लटः लिटः लुङश्च एकमेकं रूपं प्रदत्तं वर्तते। वयम् अन्यानि रूपाणि वदामः। तत्र लटि झीर्यति झीर्यतः झीर्यन्ति झीर्यसि झीर्यथः झीर्यथ झीर्यामि झीर्यावः झीर्यामः। ततः लिटि जझार जझरतुः जझरुः जझरिथ जझरथुः जझर जझर जझार जझर अणुत्तमो वा जझरिव जझरिम लुटि
तदेव ऋतो वा इति अत्रापि स्मर्तव्यं। झरिता झरितारौ झरितारः झरितासि झरितास्थः झरितास्थः झरितास्मि झरितास्वः झरितास्मः। दीर्घपक्षे झरिता झरितारौ झरितारः झरितासि झरितास्थः झरितास्थः झरितास्मि झरितास्वः झरितास्मः। लृटि अपि वृतो वा इति स्मर्तव्यं। झरिष्यति झरिष्यतः झरिष्यन्ति झरिष्यसि झरिष्यथः झरिष्यथ झरिष्यामि झरिष्यावः झरिष्यामः। दीर्घपक्षे झरिष्यति झरिष्यतः झरिष्यन्ति झरिष्यसि झरिष्यथः झरिष्यथ झरिष्यामि झरिष्यावः झरिष्यामः। लोट लकारे झीर्यतु झीर्यतात् झीर्यतां झीर्यन्तु झीर्य झीर्यतात् झीर्यतं झीर्यत झीर्याणि झीर्याव झीर्याम। लङि अझीर्यत् अझीर्यताम् अझीर्यन् अझीर्यः अझीर्यतम् अझीर्यत अझीर्यम् अझीर्याव अझीर्याम। विधिलिङि झीर्येत् झीर्येतां झीर्येयुः झीर्येः झीर्येतं झीर्येत झीर्येयं झीर्येव झीर्येम। आशीर्लिङि झीर्यात् झीर्यास्तां झीर्यासुः झीर्याः झीर्यास्तं झीर्यास्त झीर्यासं झीर्यास्व झीर्यास्म। लुङि अझारीत् अझारिष्टाम् अझारिषुः अझारीः अझारिष्टम् अझारिष्टा अझारिषम् अझारिष्व अझारिष्म इति इमानि रूपाणि लुङि भवन्ति। ततः अग्रे लृङि इटः ह्रस्वपक्षे अझरिष्यत् अझरिष्यताम् अझरिष्यन् अझरिष्यः अझरिष्यतम् अझरिष्यत अझरिष्यम् अझरिष्याव अझरिष्याम। इटः दीर्घपक्षे अझरीष्यत् अझरीष्यताम् अझरीष्यन् अझरीष्यः अझरीष्यतम् अझरीष्यत अझरीष्यम् अझरीष्याव अझरीष्याम इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रिमः धातुः अधुना पठनीयः वर्तते। तत्र व्याख्यात्रा उच्यते शूं प्राणिप्रसव इति। मूले उक्तं खलु शूं प्राणिप्रसवे इति। ततश्च कथयन्नस्ति नाम कः नाम प्रसवः इत्येतस्मिन् विषये कथयति। प्रसवः उत्पादनम् इति। अपि च कथयति शोपदेशोऽयं नाम धात्वादेशः सः इति स्मर्तव्यम्। सूयते इत्यस्ति। तर्हि लट्लकारे कथं रूपाणि सूयते सूयेते सूयन्ते सूयसे सूयेथे सूयध्वे सूये सूयावहे सूयामहे इति इमानि रूपाणि। ततः तत्र अग्रे कथयति विकल्पमिति नाम लिटि कश्चन विशेषः उच्यमानः वर्तते इति चिन्तयामि। लिटि अपि प्रथमपुरुषे मध्यमपुरुषे उच्यमानमस्ति। अस्तु, तर्हि तत्र प्रथमपुरुषे कथं रूपाणि भवेयुः? द्वित्वादिप्रक्रियां विधाय सुषुवे सुषुवाते सुषुविरे। विकल्पमिति परमपिति शेषः निषेधे प्राप्त इति मूले द्रष्टव्यं। स्वरति सूति सूयति धूयोदितो वा इति विकल्पं बाधित्वा स्वरति सूति सूति अस्ति खलु। अतः शुकः कितिति निषेधे प्राप्ते क्रादिनियमा नित्यमिट्। व्याख्याता कथयति निषेधे प्राप्ते इति पुरस्तात् प्रतिषेधकाण्डारम्भसामर्थ्यादिति भावः। सम्यक्। नाम अष्टाध्यायीक्रमे पुरस्तात् इति भावः। अतः कथयति सुषुविषे इत्येव तत्र रूपं भवति। एवं खलु। अग्रे मध्यमपुरुषस्य द्विवचने सुषुवाथे बहुवचने सुषुविध्वे
उत्तमपुरुषे सुषुवे सुषुविवहे सुषुविमहे मूले सुषुविवहे इति रूपं प्रदत्तमस्ति। ततः लुटः रूपम् एकं मूले दृश्यते सोता। कथं रूपाणि? सोता सोतारौ सोतारः सोतासि सोतास्थः सोतास्थ सोतास्मि सोतास्वः सोतास्मः। पक्षे इडपि भवति खलु स्वरति सूति स्वरति सूति सूयति धूयोदितो वा। अतः सविता सवितारौ सवितारः सवितासि सवितास्थः सवितास्थ सवितास्मि सवितास्वः सवितास्मः। एवमेव अग्रे लृटि अपि तत्र द्विविधानि रूपाणि भविष्यन्ति। इड्रहितानि सोष्यते सोष्येते सोष्यन्ते सोष्यसे सोष्येथे सोष्यध्वे सोष्ये सोष्यावहे सोष्यामहे। इट् सहितानि रूपाणि सविष्यते सविष्येते सविष्यन्ते सविष्यसे सविष्येथे सविष्यध्वे सविष्ये सविष्यावहे सविष्यामहे। ततः लोटि सूयतां सूयेतां सूयन्तां सूयस्व सूयेथां सूयध्वं सूये सूयाव नैव एषः धातुः षूँ आत्मनेपदी अस्ति। सत्यं सत्यं। सूयते सूयतां सूयेतां सूयन्तां ङित् ङित् खलु, अतः ङित्वात् आत्मनेपदत्वं। सूयस्व सूयेथां सूयध्वं सूयै सूयावहै सूयामहै। सूयानि कुतः न इति मम तत्र अवधानं गतं। यदि एतावता रूपेषु अवधानमासीत्, परन्तु आत्मनेपदम् अत्र आतहै इति यदा सूत्रं स्मृतं तदा विशेषेण बुद्धौ आयातम्। अस्तु। लङि असूयत असूयेताम् असूयन्त असूयथाः असूयेथाम् असूयध्वम् असूयै असूया नैव असूये असूयावहि असूयामहि। विधिलिङि सूयेत सूयेयातां सूयेरन् सूयेथाः सूयेयाथां सूयेध्वं सूयेय सूयेवहि सूयेमहि। आशीर्लिङि तत्र अत्रापि इड्विकल्पः खलु। सोषीष्ट सोषीयास्तां सोषीरन् सोषीष्ठाः सोषीयास्थां सोषीध्वं सोषीय सोषीवहि सोषीमहि। इटः पक्षे सविशीष्ट सविशीयास्तां सविशीरन् सविशीष्ठाः सविशीयास्थां सविशीध्वं सविशीय सविशीवहि सविशीमहि। सम्यक्। ततः लुङि तत्र इटः पक्षे असविष्ट असविषाताम् असविशत एवं खलु। असविष्ठाः असविषाथाम् असविध्वम् असविषि अस्विष्वहि असविष्वहि असविष्महि। इडभावपक्षे असोष्ट असोषाताम् असोषत असोष्ठाः असोषाथाम् असोढ्वम् असोषि असोष्वहि असोष्महि इति इमानि रूपाणि। लृङि इटः पक्षे असविष्यत असविष्येताम् असविष्यन्त असविष्यथाः असविष्येथाम् असविष्यध्वम् असविष्ये असविष्ये असविष्यावहि असविष्यामहि। लृटः अभावे नाम ईडभावपक्षे असोष्यत असोष्येताम् असोष्यन्त असोष्यथाः असोष्येथाम् असोष्यध्वम् असोष्ये असोष्यावहि असोष्यामहि इति इमानि रूपाणि एतद्धातुसम्बद्धानि भवन्ति। अग्रे धातुः वर्तते दूं परितापे। व्याख्याता कथयति पीडने पीडिती भवने वा इत्यर्थः। एवं खलु। परितापः नाम पीडनं पीडिती भवनं, परन्तु इदं मूले तु नोक्तं। व्याख्याता कथयति आद्ये सकर्मकः द्वितीये अकर्मकः। व्याख्यात्रा यदर्थान्तरं यदर्थद्वयं परितापशब्दस्य उक्तं वर्तते तत्रापि विभागं कृतवान्। मूले क्वचिदन्यत्र एवं रीत्या परितापस्य अर्थः उक्तः पूर्वम् इति द्रष्टव्यम्, अनन्तरं वक्ष्यते इत्यपि द्रष्टव्यम्। पूर्वमुक्तश्चेत् स्मर्तव्यम्, अग्रे उक्तं स्यात् चेत् द्रष्टव्यं। सद्य अहं न स्मरन्नस्मि इति अस्तु, परन्तु व्याख्यात्रा उच्यते, अतः किमपि तत्र विचिन्त्यैव कथयन् स्यात् एषः। भवतु। अयमपि ङित् वर्तते,
अतः आत्मनेपदी अयं धातुः भवति इत्यपि स्मर्तव्यम्। लटि दूयते, दूयेते, दूयन्ते, दूयसे, दूयेथे, दूयध्वे, दूये, दूयावहे, दूयामहे। लिटि दुदुवे, दुदुवाते, दुदुविरे, दुदुविषे, दुदुवाथे, दुदुविध्वे, दुदुवे, दुदुविवहे, दुदुविमहे। लुटि दविता, दवितारो, दवितारः, दवितासे, दवितासाथे, दविताध्वे, दविताहे, दवितास्वहे, दवितास्महे। लृटि दविष्यते, दविष्येते, दविष्यन्ते, दविष्यसे, दविष्येथे, दविष्यध्वे, दविष्ये, दविष्यावहे, दविष्यामहे। लोटि दूयतां, दूयेतां, दूयन्तां, दूयस्व, दूयेथां, दूयध्वं, दूयै, दूयावहै, दूयामहै। लङि अदूयत, अदूयेताम्, अदूयन्त, अदूयथाः, अदूयेथाम्, अदूयध्वम्, अदूये, अदूयावहि, अदूयामहि। विधिलिङि दूयेत, दूयेयातां, दूयेरन्, दूयेथाः, दूयेयाथां, दूयेध्वं, दूयेय, दूयेवहि, दूयेमहि। आशीर्लिङि दविशीष्ट, दविशीयास्तां, दविशीरन्, दविशीष्ठाः, दविशीयास्तां, दविशीध्वं, दविशीय, दविशीवहि, दविशीमहि। लुङ्लकारे अदविष्ट, अदविषाताम्, अदविषत, अदविष्ठाः, अदविषाथाम्, अदविध्वम्, अदविषि, अदविष्वहि, अदविष्महि। लृङ्लकारे अदविष्यत, अदविष्येताम्, अदविष्यन्त, अदविष्यथाः, अदविष्येथाम्, अदविष्यध्वम्, अदविष्ये, अदविष्यावहि, अदविष्यामहि। इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः वर्तते दीङ्क्षये इति, क्षयार्थकः। मूले दीयते इति एकं क्रियापदम् उक्तं वर्तते। लिटि विशेषः वक्ष्यते। लटः रूपाणि वदामः, ततः पूर्वं व्याख्याता किं कथयन्नस्ति इत्यपि पश्यामः। कथयति क्षयो ह्रस्वः नाशो वा, क्षय नाम ह्रस्वः नाशः वा इति। ततः लटि रूपाणि भवन्ति दीयते, दीयेते, दीयन्ते, दीयसे, दीयेथे, दीयध्वे, दीये, दीयावहे, दीयामहे। सम्यक्। लिटि तत्र विशेषः उच्यते। अग्रे सूत्रं तावत् पठनीयमस्ति अस्माभिः। सूत्रं भवति एवं दीङो युडचि ङिति इति। तत्र दीङः इति पञ्चम्यन्तं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं भवति। युड् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। अचि इति सप्तम्यन्तं, ङिति इत्यपि सप्तम्यन्तं। कच, ङच, ङम्, ङम् इतौ यस्य तत् ङित् तस्मिन् ङिति इतरेतरयोगद्वन्द्वगर्भबहुव्रीहि समासः भवति ङिति इत्यत्र। तद् वयम् आरम्भात् शृण्वन्तः स्मः, ङिति चैत्याद्यारभ्य। अस्तु, एवं तर्हि तत्र किं किम् अनुवर्तते इति विशेषः इति द्रष्टव्यमस्ति खलु। आर्तधातुके इत्यधिकृतम् अचा विशेष्यते तावदेव। तदादिविधिः दीङ् इति पञ्चमी, सप्तम्यर्थे षष्ठी, तदाह दीङः परस्य इत्यादिना सूत्रार्थः मूले द्रष्टव्यः। किं कथयति दीङः परस्य अजादेः ङितः आर्धधातुकस्य युडागमः युट् स्यात्। सम्यक्। आगमः एषः टित्वात् आद्यावयव। अतः अग्रे सर्वत्रापि अजादिः ङित् आर्धधातुकं यत्र लप्स्यते तस्य युडागमः कर्तव्यः। व्याख्याता कथयति दिदी ए नाम द्वित्वविधानानन्तरं ह्रस्वविधानानन्तरं च, अभ्यासः ह्रस्वविधानात् परं च कथयति इति स्थिते परत्वात् एरनेकाचो संयोगपूर्वस्य इति यणि प्राप्ते नित्यत्वात् युटु इति। एवं खलु। टकारः इत् उकारः उच्चारणार्थः, टित्वात् आद्यवयवः। अतः
दि दीय ए दिदीये इति भवति। दिदीये इति रूपम् इति भावः। समीचीनम्। इदानीं तत्र अग्रे कश्चन विचारः, पठितपूर्वः विचारः प्रयोगान्तरे पठितः बभूव इत्यत्र, परन्तु तत्र वुकः विषये पठितः, इदानीं युटः विषये विचारः पठ्यमानः वर्तते। वार्तिकमिदं पूर्वं पठितमेव अस्ति। अस्तु, तथापि व्याख्यातुः क्रमानुसारं गच्छामः। सः अवतरणिकां बध्नाति, कथयति। ननु युटि कृते अपि तस्य असिद्धत्वात् यणदुर्वारः, तथा च दिद्ये इति स्यात्, इकारो न श्रूयेत, यकारद्वयं श्रूयेत इत्यत आह वुग्युटाविति। वार्तिकमस्ति। वुग्युटौ उवङ्यणोः सिद्धौ वक्तव्यौ भवन्तः स्मरेयुः। बभूव इति रूपसाधनवेलायाम् अस्माभिः इदं पठितमासीत्। सम्यक्। अतः दिदीये इति रूपं भवति। सम्यक्। अन्यानि रूपाणि कथं? दिदीये, दिदीयाते, दिदीयिरे, दिदीयिषे, दिदीयाथे, दिदीयाथे, दिदीथ्वे, दिदीथ्वे, विभाषेटः इति स्मर्तव्यं। दिदीये, दिदीवहे, दिदीवहे, दिदीमहे इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे अग्रिमं सूत्रं भवति। मीनाति, मिनोति, दीङान्, ल्यपि च लुडादिषु कश्चन विशेषः वक्तव्यः वर्तते। अतः इदं सूत्रमारब्धम्। तत्र मीनाति, मिनोति, दीङाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। ल्यपि इति सप्तम्यन्तं भवति। च इति च अव्ययपदं भवति। सम्यक्। मीनातिश्च, मिनोतिश्च, दीङ च, मीनादि मिनोति दीङः, तेषां मीनादि मिनोति दीङाम् इतरेतरयोगद्वन्द्वः अत्र भवति। सम्यक्। ततः व्याख्याता कथयति। आदे च उपदेशेषिति इत्यतः आदित्यनुवर्तते। तदाह येषामात्वं स्याल्यपि। मूले सूत्रार्थः द्रष्टव्यः। येषां केषां ये धातवः अत्र परिगणिताः सन्ति तेषाम् आत्वं स्यात्। कदा? ल्यपि नाम यदा ल्यप् परतः भवति। चकारात् अशित्येच् निमित्ते। अशिति एच् निमित्ते इति कथयति। नाम ल्यपि परतः अथवा ल्यपः विषये, अपि च तत्र एच् निमित्ते इत्युक्तं। नाम अशिति एच् निमित्ते, नाम एचं कर्तुम् अशित् प्रत्ययः निमित्तं कारणीभूतः यदा परतः भवति तदा च इदम् आत्वं भवति। प्रयोगे स्फुटीभविष्यति। कथयति। चकारात् एचः अशीतीति परनिमित्तं समुच्चीयते। सम्यक्। आदेच उपदेशेषिति इत्यस्मात् सूत्रात् इति भावः। आदेच उपदेशे अशिति। आत् एच् उपदेशे अशिति, नाम अशित् परकत्वम् अपेक्षितं भवति खलु। तादृशं निमित्तम् अत्रापि स्वीकर्तव्यमिति भावः। तावदेव। कथयति। तत्र एचः इत्यनन्तरं निमित्ते इति शेषः। एज् निमित्ते अशिति प्रत्यये च परे इति फलितं। तदाह चकारात् अशिति एच निमित्ते इति समुच्चीयते इति शेषः। सम्यक्। तर्हि रूपाणि वदामः। दाता इत्यत्र तत्सर्वमस्ति खलु। एच निमित्त अशित् प्रत्ययः परतः अस्ति एव। अतः तत्र दाता, दातारौ, दातारः, दातासि, नाम तत्र दी अस्ति खलु धातु, तस्य ईकारस्य आकारः जातः तावदेव। मध्यमपुरुषे दातासे, दातासाथे, दाताद्वे, दाताहे, दातास्वहे, दातास्महे। लृडि
दास्यते दास्येते दास्यन्ते दास्यसे दास्येथे दास्यध्वे दास्ये दास्यावहे दास्यामहे। लोटी। दीयतां दीयेतां दीयन्तां दीयस्व दीयेतां दीयध्वं दीयै दीयावहै दीयामहै। लङि। अदीयत अदीयेताम् अदीयन्त अदीयथाः अदीयेथाम् अदीयध्वम् अदीये अदीयावहि अदीयामहि। विधिलिङि। दीयेत दीयेयातां दीयेरन् दीयेथाः दीयेयाथां दीयेध्वम् दीयेय दीयेवहि दीयेमहि। आशीर्लिङि। दासीष्ट दासीयास्तां दासीरन् दासीष्ठाः दासीयास्तां दासीध्वम् दासीय दासीवहि दासीमहि। सम्यक्। तत्र व्याख्याता कथयति लुङ्याः अदास्ता इति। मूले दाता दास्यते, ततः उक्तम् अदास्त अदास्थाः। अदास्थाः इति मध्यमपुरुषस्य एकवचनस्य रूपं भवति। व्याख्याता कथयति इह आत्वे कृते घुत्वे सत्स्यपि स्थाघ्वोरिच्च इति न भवति। स्थाघ्वोरित्वे नीङः प्रतिषेधः इति घुसंज्ञासूत्रभाष्यपठितवार्तिका इति भावः। अस्तु। तर्हि अदास्त अदासाताम् अदासत अदास्थाः अदासाथाम् अदाध्वम् अदासि अदास्वहि अदास्महि। लृङि। अदास्यत अदास्येताम् अदास्यन्त अदास्यथाः अदास्येथाम् अदास्यध्वम् अदास्ये अदास्यावहि अदास्यामहि इति अयम् एतावान् विशेषः तत्र भवति। एतद्धातुगतः। इदानीम् अग्रिमं धातुं पठामः। अग्रे धातुः अस्ति बीङ् विहाय सा गतौ। डयनार्थकः अयं धातुः भवति। एवं खलु। कथयति डीयते इति। मूले एकमेव रूपं दत्तमस्ति। व्याख्यात्रा अत्र चर्चा न कृता वर्तते। डीयते डीयेते डीयन्ते ङित् अस्ति, अतः अयमपि आत्मनेपदी। डीयसे डीयेथे डीयध्वे डीये डीयावहे डीयामहे। लिटि। डिड्ये डिड्याते डिड्जिरे डिड्ये डिड्जिषे डिड्याथे डिड्जिध्वे डिड्जिध्वे डिड्ये डिड्जिवहे डिड्जिमहे। लुटि। डयिता डयितारो डयितारः डयितासे डयितासाथे डयिताध्वे डयिताहे डयितास्वहे डयितास्महे। लृटि। डयिष्यते डयिष्येते डयिष्यन्ते डयिष्यसे डयिष्येथे डयिष्यध्वे डयिष्ये डयिष्यावहे डयिष्यामहे। लोटि। डीयतां डीयेतां डीयन्तां डीयस्व डीयेथां डीयध्वं डीयै डीयावहै डीयामहै। लङि। अडीयत अडीयेताम् अडीयन्त अडीयथाः अडीयेथाम् अडीयध्वम् अडीये अडीयावहि अडीयामहि। विधिलिङि। डीयेत डीयेयातां डीयेरन् डीयेथाः डीयेयाथां डीयेध्वम् डीयेय डीयेवहि डीयेमहि। आशीर्लिङि। डयिषीष्ट डयिषीयास्तां डयिषीरन् डयिषीष्ठाः डयिषीयास्थां डयिषीध्वं डयिषीध्वम् डयिषीय डयिषीवहि डयिषीमहि। लुङि। अडयिष्ट अडयिषाताम् अडयिषत अडयिष्ठाः अडयिषाथाम् अडयिध्वम् अडयिध्वम् अडयिषि अडयिष्वहि अडयिष्महि। लृङि। अडयिष्यत अडयिष्येताम् अडयिष्यन्त अडयिष्यथाः अडयिष्येथाम् अडयिष्यध्वम् अडयिष्ये अडयिष्यावहि अडयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते धीङ् आधारे। तत्र मूले लटः लिटः लुटः च एकमेकं रूपं दत्तमस्ति। धीयते दिध्येध्येता। व्याख्याता कथयति आधारः आधारणं स्थापनम् इति यावत् इति। अस्तु। तर्हि रूपाणि वदामः। धीयते धीयेते धीयन्ते धीयसे धीयेथे धीयध्वे धीये धीयावहे धीयामहे। विधिलिङि। नैव लिटि
दिद्धे दिध्याते दिद्धिरे, दिद्धिषे दिध्याते दिद्धिध्वे दिद्धिध्वे, दिद्धे दिद्धिवहे दिद्धिमहे। लुटि धेता धेतारौ धेतारः, मूले दत्तमस्ति खलु एकं रूपं। धेतासे धेतासाथे धेताध्वे, धेताहे धेतास्वहे धेतास्महे। लृडि धेष्यते धेष्येते धेष्यन्ते, धेष्यसे धेष्येथे धेष्यध्वे, धेष्ये धेष्यावहे धेष्यामहे। लोटि धीयतां धीयेतां धीयन्तां, धीयस्व धीयेतां धीयध्वं, धीयै धीयावहै धीयामहै। लङि अधीयता अधीयेताम् अधीयन्त, अधीयथाः अधीयेताम् अधीयध्वम्, अधीये अधीयावहि अधीयामहि। विधिलिङि धीयेता धीयेयातां धीयेरन्, धीयेथाः धीयेयाथां धीयेध्वम्, धीयेय धीयेवहि धीयेमहि। आशीलिङि धेषीष्ट धेषीयास्तां धेषीरन्, धेषीष्ठाः धेषीयास्तां धेषीध्वम्, धेषीय धेषीवहि धेषीमहि। लुङि तत्र अधेष्ट अधेषाताम् अधेषत, अधेष्ठाः अनिट् अस्ति खलु अयं धातु। अधेष्ठाः अधेषाताम् अधेष्ठम्, अधेषि अधेष्वहि अधेष्महि। लृङि अधेष्यत अधेष्येताम् अधेष्यन्त, अधेष्यथाः अधेष्येताम् अधेष्यध्वम्, अधेष्ये अधेष्यावहि अधेष्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे पश्यामः। धातुः वर्तते मीं हिंसायाम् इत्यस्ति। व्याख्यात्र अत्र चर्चा न क्रियते। हिंसा अत्र प्राणवियोगः इति कथयति। सम्यक् अकर्मकः एषः। अतः कथं रूपाणि? आम्, मीयते मीयेते मीयन्ते मीयसे मीयेथे मीयध्वे मीये मीयावहे मीयामहे। इति मिम्ये मिम्याते मिम्मिरे, मिम्मिषे मिम्याथे मिम्मिध्वे मिम्मिढ्वे, मिम्ये मिम्मिवहे मिम्मिमहे। लुटि मेता मेतारौ मेतारः, मेतासे मेतासाथे मेताध्वे, मेताहे मेतास्वहे मेतास्महे। लृटि मेष्यते मेष्येते मेष्यन्ते, मेष्यसे मेष्येथे मेष्यध्वे, मेष्ये मेष्यावहे मेष्यामहे। लोटि मीयतां मीयेतां मीयन्तां, मीयस्व मीयेथां मीयध्वं, मीयै मीयावहै मीयामहै। लङि अमीयत अमीयेताम् अमीयन्त, अमीयथाः अमीयेथाम् अमीयध्वम्, अमीये अमीयावहि अमीयामहि। विधिलिङि मीयेत मीयेयातां मीयेरन्, मीयेथाः मीयेयाथां मीयेध्वम्, मीयेय मीयेवहि मीयेमहि। आशीलिङि मेषीष्ट मेषीयास्तां मेषीरन्, मेषीष्ठाः मेषीयास्तां मेषीध्वम्, मेषीय मेषीवहि मेषीमहि। समीचीनं। लुङि अमेष्ट अमेषाताम् अमेषत, अमेष्ठाः अमेषाथाम् अमेष्ठ्वम्, अमेषी अमेष्वहि अमेष्महि। लृङि अमेष्यत अमेष्येताम् अमेष्यन्त, अमेष्यथाः अमेष्येथाम् अमेष्यध्वम्, अमेष्ये अमेष्यावहि अमेष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते रीङ् श्रवणे। श्रवणार्थः अस्ति, पश्यन्तु। शृणोति शृणुतः शृण्वन्ति इति अपि श्रवणार्थे प्रयुज्यते किल, शुधातुः। परन्तु अयमपि धातुः अस्ति रीङ् इति। श्रवणे इति उच्यते, क्वचित् श्रवणे इत्यपि केचन कथयन्ति। पाठभेदः अस्ति तर्हि तु द्रष्टव्यम्।
स्र इति मया अन्यत्र पाठाः दृश्यमानाः सन्ति पुस्तकेषु, अतः कौमुद्याः एव पाठभेदः, मूलपाठभेदः अत्र भिद्यन्ते। अस्तु। रीयते रीयेते रीयन्ते, रीयसे रीयेथे रीयध्वे, रीये रीयावहे रीयामहे। सम्यक्। ततः लिटि रीर्ये किं भविष्यति? द्वित्वादिकं कृत्वा रीर्ये रीर्याते रीर्यिरे, रीर्यिषे रीर्याथे रीर्यध्वे रीर्यिध्वे, रीर्ये रीर्यिवहे रीर्यिमहे। लुटि रेता रेतारौ रेतारः, रेतासे रेतासाथे रेताध्वे, रेताहे रेतास्वहे रेतास्महे। लृटि रेष्यते रेष्येते रेष्यन्ते, रेष्यसे रेष्येथे रेष्यध्वे, रेष्ये रेष्यावहे रेष्यामहे। सम्यक्। लोटि रीयतां रीयेतां रीयन्तां, रीयस्व रीयेथां रीयध्वं, रीययि रीयावहै रीयामहै। लङि अरीयत अरीयेताम् अरीयन्ता, अरीयथाः अरीयेथाम् अरीयध्वं, अरीये अरीयावहि अरीयामहि। विधिलिङि रीयेत रीयेयातां रीयेरन्, रीयेथाः रीयेयाथां रीयेध्वं, रीयेय रीयेवहि रीयेमहि। आशीर्लिङि रेषीष्ट रेषीयास्तां रेषीरन्, रेषीष्ठाः रेषीयास्थां रेषीध्वं, रेषीय रेषीवहि रेषीमहि। लुङि अरेष्ट अरेषाताम् अरेषत, अरेष्ठाः अरेषाथाम् अरेष्ठ्वम्, अरेषि अरेष्वहि अरेष्महि। लृङि अरेष्यत अरेष्येताम् अरेष्यन्त, अरेष्यथाः अरेष्येथाम् अरेष्यध्वम्, अरेष्ये अरेष्यावहि अरेष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः भवति लीङ् श्लेषणे इति। व्याख्याता कथयति लीयते लीयते लिल्ये लिल्यिषे इति इमानि रूपाणि उच्यमानानि सन्ति। ततः तत्र आत्वविकल्पः अग्रे लुडादिषु वक्ष्यते। भवतु। लटिरूपाणि वदामः। लीयते लीयेते लीयन्ते, लीयसे लीयेथे लीयध्वे, लीये लीयावहे लीयामहे। श्लेषणार्थकः धातु। लिटि कथं रूपाणि? लिल्ये लिल्याते लिल्लिरे, लिल्लिषे लिल्याथे लिल्लिध्वे लिल्लिध्वे, लिल्ये लिल्लिवहे लिल्लिमहे इति इमानि रूपाणि भवन्ति। सम्यक्। लुटि तत्र कश्चन विशेषः उच्यमानः वर्तते। तदर्थम् अग्रे सूत्रम् अस्माभिः पठनीयं वर्तते। सूत्रं वर्तते एवं विभाषा लीयते हे इति। विभाषा इति प्रथमान्तं पदं भवति। लीयते हे इति षष्ठीविभक्तेः एकवचनान्तं भवति। ष्टिपा निर्देशः अत्र कृतः वर्तते। सम्यक्। तत्र व्याख्याता कथयति अनुवृत्त्यादिकं तत्र वक्ष्यति, अग्रे वक्ष्यति। किं कथयन्नस्ति इति आदौ पश्यामः। ननु लीयतेः इति श्यनानिर्देशात् लीङ् श्लेषणे इति श्नाविकरणस्य ग्रहणं न स्यात् इत्यत आह यकानिर्देश इति। अस्य सिद्धान्तस्य अग्रे अपेक्षा भविष्यति, अतः श्रोतव्यम्। तत्र यकानिर्देशः लीयतेः इति यकानिर्देशः न तु श्यना। एवं खलु? सार्वधातुके यक् इति विहितयका लीयतेः निर्देशः स च श्यनान्तसाधारणः, श्यन् श्नान्तसाधारणः यकः उभयत्रापि साधारण्यादिति भावः। व्याख्यानादेव एतादृशः अर्थः अपि द्रष्टव्यः। सम्यक्।
अस्तु, अत्र इतोपि विशेषाः द्रष्टव्याः सन्ति। एतत् सूत्रगताः, एतद्धातुगताश्च, तान् विशेषान् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च दिवादिप्रकरणस्य अस्माकं क्रमे द्वितीयः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।